सर्वलोकाधिपो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महाभूतं सर्वभूतभवोऽहं एष मे सर्वधर्माणां जगतो मतः यद्भक्त्या पुण्डरीकाक्षं सदा परमं यो महत्तेज परमं यो परमं यो महाब्रह्म परमं यो परायणं पवित्राणां पवित्रं यो मङ्गलानां च देवतानां च भूतानां यो वेदपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं याति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृण्वापयामहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिर्गीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो